Good morning everyone. My name is Suvarma. I am studying 5th section. Shri Gurubhyo Namaha. Hayagriva Hayagriva Hayagriveeti Vadinam Naram Munchanti Papani Daritraminoyoshitaha Vishobhite cha Vaikunta Kavato Ghatanashama Shlokaptaridiyam Punyam Hayagriva Sampadam Stotram Vairajarti Proktam Patatam Sampadam Padam. Today I am chanting Bhagavad Gita 15th shloka. हरि ओम ऊर्ध्वमूलमधश्चाकम् अश्वत्थं प्रायुर्ययं छन्दांसि यस्य पर्णानि यस्यं वेद स वेदवेत् अधश्चोर्ध्वं प्रसृतार्तरस्य शाखा गुणप्रवृद्धा विषयप्रवाला अधश्वमूलान्यनुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके न रूपमत्सेह ततोपलभ्यते नान्तो न चातिर्न च सम्प्रतिष्ठा अश्वमेनं सुविरूढमूलम् अश्चङ्गशस्त्रेण दृढेन चित्वा. तत्पदं तत्परिमार्गितव्यं यस्मिन् गता निर्वर्तितव्या तमेव चाद्यं पुरुषः प्रपद्या यत्र प्रयुक्ति प्रसूता पुराणी निर्माणमोहजितसङ्गदोष अध्यात्मनित्या विनिरुक्तकामा द्वन्द्वैर्विमुक्ता सुखदुःखसौन्यै गच्छानमूढा पदमव्ययन्ता न तद्भासयते सूर्यो न शशाङ्को न पावकः यद्गत्वा न निर्वर्तन्ते तदा न परं ममः. ममैवांशो जीवलोके जीवभूता सनातनः मनसस्तानि निन्द्रियाणि प्रकृतिस्थानि कर्षित शरीरं यद्वाप्नोति यच्चान् पुत्रान् महेश्वरः गृहीत्वैतानि संयात् वायुगन्धानि वाश्रयात् स्तोत्रं च स्खलं रसं प्राणमेव वा. थैंक यू.